वर्णाः नित्याः गकारादिवर्णाः भिन्न भिन्नाः न भवन्ति वर्णानां निरवयवत्वं भवति अतः गत्वादि जातिः नास्ति इत्युक्तम्। इदानीं गत्वादि जाति निराकरणमेव विशेषरूपेण क्रियते। भेदाभेद अवभासोऽपि द्वेधा भवति। अयं ग्रन्थः कठिनः परन्तु शास्त्रदीपिका सिद्धान्तः विलक्षणः। भेदाभेद अवभासः अपि द्विधा भवति इति। कुत्रचित् भेदावभासः भवति, कुत्रचित् अभेद अवभासः भवति। भेदावभासः अभेदावभासश्च द्वेधा भवति। कथं? क्वचित् भेदः धर्मिविषयः, अभेदस्तु धर्मविषयः। क्वचित् भेदः धर्मिविषयकः प्रतीयते, नाम धर्मी भिन्नतया प्रतीयते, धर्मस्तु अभिन्नतया प्रतीयते। यथा शाबलेयादिषु अयं गौः अयमपि इति जातेः आत्मलाभः। शाबलेयः गौः, बाहुलेयः गौः इति केचन गोविशेषाः सन्ति। तेषु गोविशेषेषु एवं भवति, तत्र धर्मिणः भिन्नतया प्रतीयन्ते, धर्मस्तु अभिन्नतया प्रतीयते। अयं गौः अयमपि गौः। तर्हि गोत्वं तावत् धर्मः सः एकमेव, सः धर्मः एक एव प्रतीयते, परन्तु व्यक्तयः भिन्नाः। क्वचित्तु भेदावभासः वर्तते, क्वचित्तु भेदावभासः धर्मात् अभेदावभासश्च धर्मिणम् आलम्बते। तत्र धर्मात् भेदावभासः कुत्रचित् भवति, अभेदावभासश्च धर्मिणम् आलम्बते। क्वचित् धर्मात् भेदावभासः धर्मिणम् अभेदावभासः अवलम्बते। कथम्? एकस्मिन्नेव देवदत्ते युवा अयं, वृद्धः अयं, कृशः अयं। तत्रापि जातिः नाङ्गीक्रियते। तत्र धर्मी एकः देवदत्तः, तस्मिन् देवदत्ते अयं युवा, अयं वृद्धः, अयं कृशः इति अवगम्यते। देवदत्तः पूर्वं युवा इति गृहीतः, इदानीं तु वृद्धः इति गृह्यते। ज्ञायते वा? एवञ्च भेदाभेद अवभासः द्वेधा भवति। क्वचित् धर्मविषयकः भेदावभासः, क्वचित् धर्मिविषयकः भेदावभासः, कुत्रचित् अभेदावभासः धर्मिविषयकः, कुत्रचित् अभेदावभासः धर्मविषयकः इति उक्तमस्ति। किं भवता उक्तं? द्रुत, विलम्बित, मध्य इति भेदेन एक एव वर्णः प्रकाशते। उदात्त अनुदात्त स्वरित रूपेण एक एव वर्णः भासते। सानुनासिक निरनुनासिक भेदेन एक एव वर्णः भासते इति भवता उक्तम्। अत्र वदति द्रुत विलम्बितादि भेदः धर्मविषयकः, भेदस्तु धर्मविषयकः, धर्मिणि वर्णे अभेद एव भासते। एकस्मिन् देवदत्ते अयं कृशः, अयं वृद्धः, अयं युवा इति यथा भासते तथा इति। यतः एकस्मिन्नेव समये युवा वृद्धः इति भानं न भवति, एकस्मिन्नेव समये द्रुतं विलम्बितम् इति भानमपि न भवति, एकस्मिन्नेव समये द्रुतं विलम्बितादि भानमपि न संभवति। तथा हि ईदृशः अत्र अवभासः। अनेन अयम् आकारः, अनेन अयम् अकारः द्रुतम् उच्चारितः, अनेन विलम्बितम् उच्चारितः। एवं किल? अनेन अयम् अकारः द्रुतम् उच्चारितः, अनेन तावत् विलम्बितम् उच्चारितः। तत्र गानकालेपि एवं वर्तते किल? जगदानन्दकारक इति वदन्ति, जगदा इति वदन्ति, तत्र द्रुतं भवति, अन्यत्र विलम्बितं भवति। जगदानन्दकारक इति वर्तते गानं। न तु अयम् आकार, न तु अयम् अकारः द्रुतोऽयं विलम्बित इति, अयम् अकारः द्रुतः विलम्बितः इति ज्ञानं कस्यापि न भवति। अयम् अकारः द्रुतः,
अयम् अकारः विलम्बितः इति केनापि नोच्यते। अयम् अकारः द्रुतम् उच्चारितः, अयम् अकारः विलम्बितम् उच्चारितः। एकेव अकारः पुरुषभेदेन द्रुतम् उच्चारितः विलम्बितम् उच्चारितः। न तु अयम् अकारः द्रुतः अयं तु विलम्बितः इति नास्ति। येन धर्मिभेदः जातिश्च क्रियेया ताम् ज्ञातं वा। तत्र किं भवति, अकारः भिन्न भिन्नः नास्ति, उच्चारणं तु भिन्न भिन्नम् अस्ति। ननु कार्श्यादीनां क्रमवर्तित्वात् एकस्मिन् देवदत्ते युक्तसमावेशः, एकः देवदत्तः स्थूलः भवति, कदाचित् तस्य किं भवति, मधुमेहरोगः भवति, सा कृशः जातः। कार्श्यादीनां क्रमवृत्तित्वात् एकस्मिन् देवदत्ते युक्तः समावेशः। अनुनासिकादीनां धर्माणां युगपत् अनेक वक्तृ उच्चारिते वर्णे समवेतानां कथम् एकवर्ण विषयत्वं सम्यक् पृच्छति। तत्र एकः देवदत्तः कदाचित् कृशः, कदाचित् वृद्धः स्थूलः, कदाचित् युवा, कदाचित् वृद्धः, तदनन्तरं युवा इति तु नास्ति, प्रथमतः युवा अनन्तरं वृद्धः, परन्तु क्रमवर्तित्वम् अस्ति। तत्र अनुनासिकत्वादयः धर्माः क्रमवृत्तयः न भवन्ति। अनुनासिकादीनां तु धर्माणां युगपत् अनेक वक्तृ उच्चारिते वर्णे समवेतानां कथम् अनेकवर्णविषयत्वम् इति प्रश्नः। युगपदेव देवदत्तः, यज्ञदत्तः, विष्णुमित्रः सर्वेपि अकारम् उच्चारयन्ति। एकः अनुनासिकरूपेण, कश्चित् अननुनासिकरूपेण तत्र उच्चारयति। एकस्मिन् देवदत्ते कार्श्यादीनां क्रमवर्तीनां समावेशो युक्तः कथम् अनुनासिकत्वादीनां धर्माणां युगपद अनेक वक्तृ उच्चारिते वर्णे समवेतानां कथम् एकवर्ण विषयत्वं। तत्र वदति विरुद्ध धर्मान् एको धर्मी युगपत् न बिभर्ति। विरुद्ध धर्मान् कश्चन पुरुषः वर्तते, ज्ञानी वर्तते, सा अज्ञानमपि बिभर्ति इति नास्ति किल। ज्ञानी नाम तत्त्वज्ञानवान् इत्यर्थः। तत्त्वज्ञानं तत्त्वविषयक अज्ञानञ्च युगपत् कश्चन बिभर्ति इति नास्ति। न हि विरुद्ध धर्मान् एकः धर्मी युगपत् बिभर्ति। सत्यं न त्वेते परमार्थतः वर्णधर्माः, ध्वनिधर्मास्तु एते वर्णे केवलम् आभासन्ते। अयमेव सिद्धान्तः। अनुनासिकत्वं, निरनुनासिकत्वं, द्रुतत्वं, विलम्बितत्वं, एतत् सर्वं वर्णधर्मः न ध्वनिधर्मः। तत्र ध्वनिः अन्यः, वर्णः अन्यः। वर्णः नित्यः, ध्वनिः अनित्यः। ध्वनिः वर्णम् अभिव्यञ्जयति। यथा अल्पे महति वा दर्पणे युगपत् दृश्यमाने मुखे अल्पत्वं महत्त्वं च। तत्र एकस्मिन्नेव समये अस्माकं मुखं बहुषु दर्पणेषु दृश्यते। तदानीं किं भवति, अयं दर्पणः, अयं बहवः दर्पणाः, एते दर्पणाः तत्र भिन्न भिन्न रूपेण मुखं प्रदर्शयन्ति। तस्मात् वर्णस्य व्यक्त्येकत्वेपि न विरोधयति अप्रामाणिकी गत्वादि जाति। वर्णः एक एव, वर्णानां बहुत्वे एव वर्णानां बहवः गकाराः यदि भवन्ति तदानीमेव गत्वजातिः स्वीकर्तव्या। एवं एतावत् जातं वा, तथा च किं जातं, सिद्धान्तं तु स्पष्टीकृतवान्। गत्वजातिः नास्ति, गकारस्य एकत्वात् एकव्यक्तिकत्वं जातित्वे बाधकम्, आकाशत्वं न जातिः इति वदामः किल, तद्वत्। एवं गोशब्द अवयव्यपि गकारादीनाम् अयौगपद्यात्
सर्वगतत्वाच्च अवयव्यारंभ असामर्थ्यात् गोशब्दः इति कश्चन अवयवी खण्ड्यते गोशब्दः इति कश्चन अवयवी नास्ति गकार गौः इति गोशब्दो नाम गौः इति शब्दः गकार औकार विसर्जनीयाः तत्र सन्ति तत्र एतैः वर्णैः गौः इति अवयवी आरभ्यते इति वक्तव्यं तदपि अयुक्तम् गकारादीनाम् अयौगपद्यात् गकारादयः युगपत् न भवन्ति सर्वगतत्वाच्च अवयवी आरंभ असामर्थ्यात् गकारादयः युगपत् न भवन्ति गकारादयः युगपत् न भवन्ति एते सर्वगताः गकारादयः सर्वगताः युगपत् नारभ्यन्ते तर्हि अवयविनं कथम् आरभेरन् पश्यन्तु बहवः तन्तवः युगपत् एकत्र तिष्ठन्ति ते तन्तवः एकं पटम् आरभन्ते तद्वत् एते गकारादयः युगपत् न भवन्ति नाम युगपत् न उच्चार्यन्ते तेषां मते पूर्वपक्षिणां मतेन सिद्धान्तिनां मते तत्र तु युगपत् नोच्चार्यन्ते किल युगपत् गकारादयः युगपत् जन्यन्ते इति मास्तु युगपत् न उच्चार्यन्ते तत्र तार्किकाणां मते भवदुक्तरीत्या युगपत् न जायन्ते अनित्यत्ववादिनः ते परन्तु सर्वगतत्वाच्च इति पंक्तिरस्ति अतः सिद्धान्तमाश्रित्य वदति गकारादयः सर्वगताः अतः सर्वगताः नाम विभुपदार्थाः सर्वत्र वर्तमानाः कथम् अवयव्यारम्भकाः भवेयुः अमूर्तत्वादिति वा अमूर्तत्वादिति समीचीनम् इदमपि कारणं भवति उदाहरणं वदामि अमूर्तत्वं हेतु समीचीनं तस्य विशदीकरणं कथम् इति चेत् आकाशः सर्वगतः दिक् सर्वगता आत्मा सर्वगतः एते त्रयः मिलित्वा एकम् अवयविनम् आरभन्ते वा तथा नास्ति तदेव वदति सर्वत्र हि कारणपरिमाणात् अधिकं कार्यपरिमाणं तन्तुपटयोरिव न च विभुभ्यः वर्णेभ्यः परिमाणाधिक्यं कस्यचित् भवति वर्णाः एते गकारादयः वर्णाः विभुरूपाः भवन्ति विभुभ्यः एतेभ्यः परिमाणाधिक्यं न हि भवति न च विभुभ्यः वर्णेभ्यः परिमाणाधिक्यं कस्यचित् भवति अतः नास्ति अवयवी तदभावे च तदाधारं गोशब्दत्वं दूरापास्तम् तत्र अवयवी नास्ति चेत् गोशब्दः इति कश्चन अवयवी नास्ति चेत् गोशब्दे गोशब्दत्वम् इति किञ्चित् अस्ति इति वक्तुं न शक्यते घटः इति कश्चन पदार्थः अस्ति चेदेव घटत्वं तत्र अस्ति इति वक्तुं शक्यते गोशब्दः इति कश्चन पदार्थः अस्ति चेदेव गोशब्दत्वं तत्र अस्ति इति वक्तुं शक्यते अवगतं वा तदभावे च तदाधारं गोशब्दत्वं दूरापास्तम् तस्माद् वर्णाः एव शब्दः अनारब्धे तु गोशब्दे गोशब्दत्वं कथं भवेत् इति वार्तिकम् गोशब्दः इति कश्चन गोशब्दत्वं कुत्र भवति अनारब्धे तु गोशब्दे गोशब्दः इति अवयवी न जन्यते चेत् गोशब्दत्वम् इति जातिः कुत्र भवेत् तस्य वार्तिकस्य अयमेव अर्थः तस्माद् वर्णाः एव शब्दाः आह गृह्णीमये तत् अवयवावयविगत्वादिकं नास्ति इति न तु वर्णा एव शब्दाः इति वदति अवयवावयविभावः नास्ति गकारः अवयवः गोशब्दः अवयवी इति तु न स्वीकुर्मः यतः अवयव अवयविभावः नास्ति इति गृह्णीमः पूर्वपक्षी वदति गत्वं जातिः नास्ति इत्यपि स्वीकुर्मः परन्तु वर्णाः एव शब्दाः इति कथं स्वीकुर्मः स्फोटवादे प्रविशति वर्णाः एव शब्दाः इति वयं कथं स्वीकुर्मः अर्थप्रत्ययानुपत्तेः वर्णाः एव शब्दाः इति भवति तर्हि अर्थप्रतीतिः न स्यात् कुतः
तथा हि न हि एकाक्षरविज्ञानात् अर्थधीरुपजायते। तत्र वदति न हि एकाक्षरविज्ञानात् अर्थधीरुपजायते वाचश्च क्रमवर्तित्वात् साहित्यं नावकल्पते इति। न हि एकाक्षरविज्ञानात् अर्थधीरुपजायते। गौः इति शब्दः, गौः इति शब्दः, गकारः भवता ज्ञातः, गकारः भवता ज्ञातः, गकारो ज्ञातश्चेत् गौः ज्ञायते वा? न हि एकाक्षरविज्ञानात् अर्थधीः उपजायते। तर्हि वर्णाः एव अर्थप्रत्ययायकाः इति कथं वक्तुं शक्यते? वर्णाः अर्थप्रत्ययायकाः इति कथं वक्तुं शक्यते इति। न हि एकाक्षरविज्ञानात् अर्थधीरुपजायते वाचश्च क्रमवर्तित्वात् साहित्यं नावकल्पते। तत्र वदति न तथा नास्ति। गकारः औकारः विसर्जनीयः, एते सर्वेपि क्रमे युगपत् भवन्ति। युगपत् किं अर्थप्रत्यायनं कुर्वन्ति। सहिताः एते वर्णाः अर्थप्रत्यायकाः इति ब्रूमो वा इति चेत् वाचश्च क्रमवर्तित्वात् साहित्यं नावकल्पते। वाक् तु क्रमवर्तिनी वर्तते, अतः साहित्यं नावकल्पते, साहित्यं तु न भवति। वाचश्च क्रमवर्तित्वात् साहित्यं नावकल्पते। वाक् यतः क्रमेण किल वदति अयं, साहित्यं कथं भवति? मम पितामहः, मम पितरः, अहं, मम पुत्रः, वयं सर्वे सहैव वर्तामहे इति वक्तुं शक्यते वा? अन्ततो गत्वा एवं भवितुम् अर्हति। प्रपितामहस्य विषये किं भवति? तत्र सहवर्तित्वं तावत् भिन्नभिन्नकालीनानां न भवति किल। वाचश्च क्रमवर्तित्वात् साहित्यं नावकल्पते इति प्रश्नः। अतः वर्णानां अर्थप्रत्यायकत्वं नास्ति इति प्रश्नः उच्यते। यथा आग्नेयादि कर्माणि क्रमवर्तीनि सन्त्यपि, आग्नेयादि कर्माणि क्रमवर्तीनि सन्त्यपि, क्रमवर्तीनि भवन्ति। आग्नेयादि कर्माणि क्रमवर्तीनि भवन्ति। संहत्य कुर्वते कार्यम् एकं वर्णाः तथैव नः। एते संहत्य कार्यं कुर्वन्ति। तत्र किं करोति? प्रथमतः अमावास्या भवति, अमावास्यातः अनन्तरप्रतिपदि आग्नेयः ऐन्द्राग्नः करोति। नासोमयाजी सन्नयेदित्यस्ति। ऐन्द्रं दधि ऐन्द्रं पयः करोति, अयम् असोमयाजी चेत् ऐन्द्राग्नं करोति। तथैव अग्निशोमयस्य विषयेपि तत्र विकल्पः वर्तते। अनन्तरं किं करोति? पौर्णमासीतः अनन्तरं प्रतिपद् भवति, तस्यां प्रतिपदि इष्टित्रयं करोति। क्रमवर्तीनामपि एतेषां तत्र युगपत् कार्यकारित्वं भवति किल। संहत्य कार्यकारित्वं भवति। अपूर्वाणि तत्र तिष्ठन्ति। तत्र अग्निशोमी विषये वर्तते। आग्नेयो वै ब्राह्मणः स सोम, आग्नेयो वै ब्राह्मणः सा देवतया अग्निशोमीयो भवति, सोमेन अनिष्ट्वा इति किमपि वाक्यमस्ति। अग्निशोमीयस्य विषयेपि एवं विकल्पः भवति। संहत्य कुर्वते कार्यम् एकं वर्णाः तथैव न। ननु क्रमवर्तिनामपि उत्पत्त्यपूर्ववशेन युक्तं साहित्यम्। आग्नेयादयः क्रमवर्तिनः, तथापि उत्पत्त्यपूर्वाणि तिष्ठन्ति, तानि संहत्य कार्यं कुर्वते। वर्णानां कथं? वर्णास्तु नित्याः। वर्णैः कथम् इति चेत् तेषामपि संस्कारेण भविष्यति। तेषामपि संस्कारेण वर्णसंस्काराः वर्तन्ते, तेषामपि संस्कारेण भविष्यति साहित्यं भविष्यति। संस्कारद्वारा साहित्यं भविष्यति। यदेवम् आग्नेयादिषु यथा हि तेषां शास्त्रेण संहत्यकारित्व अवगमात् स्वरूपतश्च तदर्थ संभवात् अपूर्वं तदसंभवात् अपूर्वं द्वारं कल्प्यते। तत्र आग्नेयादयः संहत्य फलकारिणः इति शास्त्रेण अवगतम्।
शास्त्रेण आग्नेयादयः संहत्य फलकारिणः इति अवगतम्। स्वरूपतश्च आग्नेयादीनां फलजनकत्वं न संभवति। स्वरूपतः आग्नेयादीनां फलजनकत्वं न संभवति, यतः आग्नेयादयः भिन्न भिन्न काले कृताः सन्ति। किं कर्तव्यम्? अपूर्वं द्वारं कल्प्यते। तथा वर्णानामपि एकैकशः अभिधान अदर्शनात् सकलोच्चारणे च अवगमात् संहत्यकारित्वे निश्चिते स्वरूपेण असंभवात् संस्कारकल्पनं युक्तमेव। वर्णाः एकैकशः नोच्यन्ते। ग औ विसर्गः। तत्र वर्णानामपि एकैकशः अभिधान अदर्शनात्, वर्णानामपि एकैकशः अभिधानं तावत् नास्ति। अस्ति वा कुत्रापि? ग औ इति पृथक् न उच्चारयति। परन्तु क्रमेणैव वदन्ति खलु तदेव। क्रमेण वदन्तु। दर्शनात् इति चेत् एकैकशः इत्यस्य अर्थः एकैकशः, तथा एकैकशः। आग्नेयमात्रं कृत्वा कश्चित् उपरमते वा? उपरमति। आग्नेयमात्रं कृत्वा कश्चित् न उपरमति। दधियागं करोति, पयोयागं करोति, एवं पौर्णमासी इष्टि अपि करोत्येव। आग्नेयमात्रं करोति वा? इष्टिः क्रियते इत्युक्त्वा षड्यागेषु एकैकयागं कश्चन करोति वा? न करोति। तद्वत् प्रकृतेऽपि गकारमात्रं कश्चन उच्चारयति वा? न। तदनन्तरम् औकारम् उच्चारयति। तदनन्तरं यदा गकारम् आरभते तदानीम् औकारमपि वदति, विसर्जनीयमपि वदति। सकलोच्चारणे च अवगमात् ग औ विसर्गः इति त्रीन् वर्णान् अयं वदति चेत् अनन्तरम् अवगम्यते अयं किमर्थं क्रमेण गकारादीन् वर्णान् अभिधत्ते। अयं क्रमेण किमर्थं गकारादीन् वर्णान् अभिधत्ते इति सः किं करोति? चिन्तयति। ओहो, एते सर्वेपि वर्णाः संहत्य किञ्चित् कार्यं करिष्यन्ति। तर्हि किम् आयाति? स्वरूपेण गकारस्य वा औकारस्य वा विसर्गस्य वा कार्यकारित्वं नास्ति। संस्कारः कल्पनीयः। यथा तत्र अपूर्वं कल्प्यते। वो आग्नेययागमात्रं कृत्वा कश्चित् तिष्ठति वा? षड्यागान् करोति किल क्रमेण। तद्वत् अत्रापि षड् वर्णाः अत्रापि भवन्ति। तद्वदेव च एककर्तृकत्वं क्रमविशेषश्च आद्रीयते। एककर्तृकत्वं तत्र आग्नेयः केनचित् क्रियते, दधियागः अन्येन क्रियते चेत् भवति वा? तथा न भवति। एवं भवति वा? न केवलं तत् अस्माकं सन्ध्यावन्दनम् अस्ति। सन्ध्यावन्दनं तत्र अर्घ्यप्रदानम् अहं करोमि। तत्र मम शिष्यः जपं करोति इत्युक्तौ अस्य किं भवति? किमपि न भवति, शून्यं भवति। स्वकार्यं स्वेनैव कर्तव्यमस्ति किल। आग्नेयादयः षड्यागाः एकेनैव अनुष्ठातव्याः। तद्वदेव च एककर्तृकत्वं क्रमविशेषश्च आद्रियते विपर्ययेण अर्थाभिधान आदर्शनात्। एवं किल। पश्यतु, एक एव कर्ता उच्चारयिता भवति, क्रमेणैव अभिधत्ते। गकार औकार विसर्जनीयाः इत्येव अभिधत्ते। विसर्जनीयः औ ग इति यदि अभिधत्ते अर्थबोधः भवति वा? न भवति। विपर्ययेण अर्थाभिधान आदर्शनात् इति। इतः परं नन्वेवं प्रतिवर्णं संस्कारकल्पनाद् अनेककल्पना स्यात्। प्रतिवर्णं संस्कारकल्पना यदि क्रियते तदानीम् अनेककल्पना स्यात्। तद्वरम् एकमेव शब्दतत्त्वं कल्पितम्। यदपेक्षया एकमेव शब्दतत्त्वं कल्प्यताम्। एकमेव शब्दतत्त्वं कल्प्यताम् इति। नैवं दृश्यादर्शनेन निरस्तत्वात्। किम् एकमेव शब्दतत्त्वं? स्फोटः इति नाम। स्फोटः इति सः स्फोटः एव स्वीक्रियताम्। किमर्थं? स्फोटः एव शब्दतत्त्वं, तदेव स्वीक्रियताम् चेत् एकैकवर्णं स्वीकृत्य तस्य उच्चारणं स्वीकर्तव्यम्। अनन्तरम् एकैकवर्ण उच्चारणेन कश्चन संस्कारः भवति इति स्वीकर्तव्यम्। एते संस्काराः सहिताः सन्तः अर्थप्रत्यये उपकरिष्यन्ति इति वक्तव्यम्।
एतत् सर्वं किमर्थं शब्दतत्त्वम् इति एकम् अधिकं स्वीक्रियताम् इति चेत् नैवं दृश्यादर्शनेन निरस्तत्वात् दृश्य अदर्शनेन निरस्तत्वं दृश्यादर्शनेन निरस्तत्वम् इति वर्तते। दृश्यादर्शनं नाम योग्यानुपलब्धिः योग्यानुपलब्ध्या निरस्तत्वं वर्तते। शब्दो हि प्रत्यक्षग्राह्यः अभ्युपगम्यते। शब्दः योग्यानुपलब्धिः स्फोटः इति अस्ति कश्चन अस्ति चेत् उपलभ्यतां नोपलभ्यते अतः स्फोटो नास्ति इति वदन्ति। शब्दो हि प्रत्यक्षग्राह्यः अभ्युपगम्यते। शब्दः प्रत्यक्षग्राह्यः अस्माभिः अभ्युपगम्यते। न च प्रत्यक्षेण वर्णातिरिक्तं किञ्चित् प्रकाशते। प्रत्यक्षेण वर्णातिरिक्तं किञ्चित् न ज्ञायते तेन नास्ति इति अवगच्छामः। तत्र शब्दतत्त्वम् इति भर्तृहरिणा उक्तमस्ति। तत्र शब्दतत्त्वं तेनैव विस्तृतरूपेण उक्तमस्ति। स्फोटविषये भाष्येपि तत्र वर्तते इति वदन्ति। भाष्यं नाम महाभाष्यं। सूत्रशब्देन पाणिनिसूत्रम् उच्यते, भाष्यशब्देन महाभाष्यम् उच्यते। तदेव व्यवहारः तथैव वर्तते। परन्तु ब्रह्मसूत्राणि येषां सूत्रत्वम् अञ्जसा इति ब्रह्मसूत्राणां सूत्रत्वं सर्वथा समञ्जसं भवति इति तत्र पुराणे उक्तमस्ति। परन्तु सूत्राणां लौकिकरीत्या घटनं यद् अस्ति तत् पाणिनिसूत्रेष्वेव सम्यक् अस्ति, तथा अन्यत्र नास्ति इति अस्माकं गुरवः सर्वदा वदन्ति स्म। ब्रह्मसूत्राणि उत्कृष्टानि इत्यत्र संशयः नास्ति। लौकिकरीत्या अहं वदामि, लौकिकग्रथनरीतिः काचन वर्तते किल, तया रीत्या पश्यामश्चेत् पाणिनिसूत्राणि विशिष्टानि सन्ति। महाभाष्यं भाष्यं च महाभाष्यं महाभाष्यम् आश्रित्य एव सर्वे भाष्यकाराः भाष्यं प्रसन्नगम्भीरम् इति वदन्ति। तत्र क्लेशः कः भवति, इदानीन्तनापि भाष्यं लिखन्ति अस्माकं भाष्यमपि महाभाष्यतुल्यम्, अस्माकं भाष्यमपि महाभाष्यतुल्यम् इति वदन्ति। अयमेव क्लेशः भवति। अस्तु वदन्तु। तत्र वदति शब्दो हि प्रत्यक्षग्राह्यः अभ्युपगम्यते। शब्दः प्रत्यक्षग्राह्यः वर्तते, परन्तु प्रत्यक्षेण वर्णातिरिक्तः कश्चन शब्दः नावगम्यते। त्वयापि हि शब्दतत्त्वं कल्पयित्वा भवानपि किं करोति, शब्दतत्त्वं कल्पयति, संस्कारमपि कल्पयति, शब्दतत्त्वं क्षन्तव्यं। स्फोटवादं खण्डयति ग्रन्थकारः। त्वया वैयाकरणेनापि हि शब्दतत्त्वं कल्पनीयं, संस्कारकल्पनापि तवापि अपेक्षिता। कथम् इति चेत् ध्वनयः स्फोटस्य अभिव्यञ्जकाः भवन्ति। तेषां मते गौः इत्यत्र कश्चन शब्दः वर्तते, शब्दतत्त्वं किञ्चित् वर्तते। तत् शब्दतत्त्वं गकारादिभिः वर्णैः ध्वनिरूपैः अभिव्यज्यते। तेषां मते गकारादयः वर्णाः ध्वनिरूपाः। ध्वनयो हि न प्रत्येकं स्फोटम् अभिव्यञ्जति इति बहुवचनं, व्यनक्ति इति एकवचनं, व्यनक्ति व्यङ्क्तः व्यञ्जति। ध्वनयो हि न प्रत्येकं स्फोटम् अभिव्यञ्जति एवं किल। तत्र गौः इति प्रयुज्यते, तत्र गकारः इति एकः ध्वनिः, सः ध्वनिः स्फोटं न अभिव्यनक्ति। औकारः अपेक्षितः, विसर्जनीयः अपेक्षितः। परन्तु साहित्यं कथं भवति, क्रमवर्तिनः एते ध्वनयः संस्कारद्वारमेव अभिव्यञ्जकत्वम् इति वक्तव्यम्। अत्र पश्यतु, अर्थप्रत्यायकत्व वर्णानाम् अर्थप्रत्यायकत्वपक्षे संस्कार साहित्यम् अस्माभिः अङ्गीकृतं। भवान् अतिरिक्तं शब्दतत्त्वं प्रत्यक्ष अग्राह्यं किञ्चित् कल्पयति, परन्तु तस्य शब्दतत्त्वस्य अभिव्यक्तिः तु नास्ति। योग्यानुपलब्धि निरस्तत्वं वर्तते, योग्यानुपलब्धि पराहतत्वं वर्तते। परन्तु अस्तु किञ्चित् शब्दतत्त्वं तत् वर्णैः
ध्वन्यात्मकैः अभिव्यज्यते इति भवान् यदि वदति तथा पृच्छामः शब्दतत्त्वमपि अतिरिक्तं स्वीक्रियते संस्कार साहित्यमपि स्वीक्रियते अस्माभिस्तु शब्दतत्त्वं न स्वीक्रियते वर्णाः परिदृश्यमानाः वर्णाः एव अर्थप्रत्यायकाः तेषां क्रमवर्तित्वात् उच्चारणस्य तेषाम् उच्चारणस्य क्रमवर्तित्वात् तत् संस्कारद्वारकत्वं स्वीक्रियते इति स्यान् मतं प्रत्येकमेव नादाः शब्दम् अभिव्यञ्जन्ति केचन वदन्ति एकैकनादः नादो नाम ध्वनिः एकैकनादः शब्दम् अभिव्यञ्जति अभिव्यञ्जन्ति इति प्रयोगः अत्र अस्ति अभिव्यञ्जयन्ति वा द्रष्टव्यम् एकैकः नादः शब्दम् अभिव्यञ्जयति तर्हि उत्तरनादवैयर्थ्यं सर्वेषां नादानां ध्वनीनाम् अभिव्यञ्जकत्वं यदि स्वीक्रियते तर्हि संस्कारसाहित्यम् अपेक्षितम् अत्र वदति सर्वेपि नादाः अपेक्षितः परन्तु एकैकनादः शब्दाभिव्यञ्जकः शब्दो नाम स्फोटः एकैकनादः स्फोट अभिव्यञ्जकः इति चेत् तत्र वदति उत्तरनादवैयर्थ्यं प्रथमनादेनैव शब्दस्य अभिव्यञ्जने अभिव्यक्तौ उत्तरनादः किमर्थः इति चेत् पूर्वैः नादाः शब्दम् अस्फुटम् अभिव्यञ्जन्ति उत्तरोत्तरे स्फुटतरञ्च अभिव्यञ्जन्ति इति न उत्तरेषाम् अनर्थक्यम् तत्र वदति प्रथमतः सामान्यतः गकारः इति नादः आगतः शब्दतत्त्वं किञ्चित् अभिव्यक्तम् अनन्तरम् औकारः इति अन्यो नादः आगतः स्फुटतरम् अभिव्यक्तिः जाता शब्दतत्त्वस्य अनन्तरम् इतोपि स्फुटतरम् अभिव्यक्तिः भवति इति यद्येवं ततः एव उत्तरोत्तरे नादाः स्फुटाभिव्यक्ति समर्थाः तैरेव भवितव्यम् अलं पूर्वैः तर्हि सर्वोत्तरतया यो नादः वर्तते स एव भवतु पूर्वनादाः किमर्थः किल इदानीं दश जनाः सन्ति वेदपारायणं कुर्वन्ति तत्र एकः किञ्चित् वदति अन्यः ततोपि सम्यक् वदति अन्यः ततोपि सम्यक् वदति दशमः कश्चित् वदति सः सम्पूर्णतया सम्यक् वदति तर्हि स एव अस्तु वेदपारायणार्थम् इति वदन्ति किल परन्तु तथा न वदन्ति वेदपारायणे कुतः इत्युक्तौ अन्ये तावत् तदपेक्षया किञ्चित् अल्पीयांशः भवन्ति चेदपि मध्ये मध्ये विच्छेदः भवति चेत् वक्तव्यं किल तदर्थम् अन्ये स्थाप्यन्ते इदं तु पौरोहित्ये वक्तुं शक्यते तत्र यदि उत्तरोत्तरनादाः स्फुटतरम् अभिव्यञ्जकाः तर्हि ते एव भवन्तु ननु न कश्चिदपि नादः स्वतः अस्य स्फुटाभिव्यक्तिं करोति किन्तु सर्वे ते प्रत्येकं व्यञ्जकाः स तु न द्रागेव स्फुटम् अवभासते प्रथमम् अस्फुटावभासितः सन् पुनः पुनः श्रूयमाण स्फुटो भवति तद्यथा दूराद् अवस्थितः सहकारः प्रथमं हस्तिपलालकूटादि साधारण रूपेण प्रतिभातः पुनरालोच्यमानः वृक्षात्मना प्रकाशते पुनः सहकारात्मना स्फुटो भवति तद्वदेव द्रष्टव्यम् इति अत्र पूर्वपक्षी वदति न कश्चिदपि नादः स्वतः अस्य स्फुटाभिव्यक्तिं करोति ये कोऽपि नादः अस्य शब्दतत्त्वस्य स्फुटाभिव्यक्तिं न करोति सर्वे ते नादाः प्रत्येकं व्यञ्जकाः गौः इत्यत्र त्रयः शब्दाः मया किमर्थं गो शब्दः उच्यते सर्वथा इत्यत्र अत्र गौर् इत्यत्र कः शब्दः गकार औकार विसर्जनीयाः इति भगवान् उपवर्षः इति भाष्यं गो शब्दम् आश्रित्य एव भाष्यं प्रवृत्तम् अत्र पश्यतु एकैकः शब्दः स्फुटाभिव्यक्तिं न करोति स्वतः इतर निरपेक्षतया स्फुटाभिव्यक्तिं न करोति पुनः पुनः श्रूयमाणः स्फुटो भवति पुनः श्रूयमाणः स्फुटो भवति स तु न द्रागेव स्फुटम् अवभासते तत्र इदं शब्दतत्त्वम् अस्ति किल सः नाम शब्दः स्फोटः द्रागेव न साक्षादेव झटित्येव स्फुटं नावभासते प्रथमम् अस्फुटम् अवभासितः
सन् पुनः पुनः श्रूयमाणः स्फुटो भवति। गकार औकार विसर्जनीयेषु एकः शब्दः स्फुटावभासकः अपरः शब्दः स्फुटतर अवभासकः इति नास्ति। तथा सति स एव शब्दः अस्तु इति प्रश्नः भवति। अत्र एवं भवति, गकार औकार विसर्जनीयाः भवन्ति किल, गकार औकार विसर्जनीयाः भवन्ति किल, तेषु एकैक शब्दः अपि स्फुटाभिव्यञ्जकः एव, सर्वेपि शब्दाः स्फुटाभिव्यञ्जकः एव। परन्तु पुनः पुनः सः शब्दः शब्देन शब्दो नाम स्फोटः, सः स्फोटः पुनः पुनः एकैकेन नादेन अभिव्यञ्जनीयः भवति। पुनः पुनः उदाहरणं वदति, दूरात् अवस्थितः सहकारः, सहकारो नाम आम्रवृक्षः, सहकारतरुः आम्रवृक्षः, आम्रवृक्षः दूरात् दृष्टः अन्धकारे। तत्र इदं सर्वोऽपि भ्रमः अन्धकारे एव उक्तः अस्ति प्राचीनैः। अस्माभिस्तावत् इदानीन्तनकाले अन्धकारः अनन्तरं दिवाकालः इति भेदः न दृश्यते। तथा विद्युत् आधिक्यं वर्तते, प्रातःकाले यथा दृश्यते तथा दृश्यते, एवं किल। परन्तु प्राचीनकाले रज्जुसर्पभ्रमः एवम् अस्ति किल, रज्जुसर्पभ्रमः इत्यादि भ्रमाः सन्ति किल, ते सर्वेपि अन्धकारे एव, स्थाणुर्वा पुरुषो वा इत्येतत् ये सर्वं। परन्तु शुक्तिरजितभ्रमः एव चाकचक्यादिना भवति, दिवा भवति। अस्तु, अत्र सहकारवृक्षः दृष्टः, प्रथमं हस्तिपलालकूटादि साधारणरूपेण प्रतिभातः। ओ हस्ति वा इति चिन्तितवान्। सहकारतरुं हस्तित्वेन जानाति। पलालकूट नाम तत्र तमिळ् भाषायां वेक्कल्पोर् इति उच्यते। शुष्कतृण समूहः भवति किल, तद्रूपेण अवभातः। पुनः आलोच्यमानः वृक्षात्मना प्रकाशते, पुनः पुनः आलोच्यते चेत् वृक्षः इति ज्ञायते। अनन्तरम् आलोच्यमानः सहकारः इति ज्ञायते। तद्वदेव द्रष्टव्यं। नाम एकः स्फुटावभासकः अन्यः स्फुटतरावभासकः इति नास्ति। पुनः पुनः तत्र अवभासनम् अपेक्षितं, पुनः पुनः अवभासनम् अपेक्षितम् इति सः उक्तवान्। तत्र खण्डनम् उच्यते, यद्येवं ययेव ते पूर्वैः नादैः तैरेव अभ्यस्यमानैः ईदृशी स्फुटाभिव्यक्तिः स्यात्, उत्तरैर्वा केवलैः अभ्यस्यमानैः तत्र विजातीय नादाश्रयणम् अनर्थकम्। तर्हि सर्वे नादाः एकरूपाः, परन्तु पुनः पुनः तत्र नादाः शब्दतत्त्वम् अभिव्यञ्जन्ति इति भवता उच्यते चेत्, तर्हि गकारः एव अभिव्यञ्जकः भवतु, औकारः एव अभिव्यञ्जकः भवतु। पुनः पुनः औ इत्येव उच्यताम्, ग इत्येव उच्यताम्। अवगम्यते वा? यतः सर्वेषां साम्यम् उक्तं, किमर्थं विजातीयनादः प्रथमतः गकाराख्यः नादः अनन्तरम् औकाराख्यः नादः इति किमर्थम् इति। तथा प्रत्येकं हि व्यञ्जकत्वे सति उत्तरैः अस्फुटाभिव्यक्तिः पूर्वैश्च स्फुटाभिव्यक्तिः स्यादिति व्युत्क्रमेणापि उच्चारणं स्यात्। सर्वेपि समानरीत्या अभिव्यञ्जकाः यदि तर्हि उत्तरैः अस्फुटाभिव्यक्तिः, तत्र सर्वे समानाः, परन्तु एकवारं उच्चार्यते चेत् स्फुटाभिव्यक्तिः न जायते। पुनः उच्चार्यते चेदेव स्फुटाभिव्यक्तिः भवति। सहकार वृक्ष अभिव्यक्ति विषये उक्तं किल, तद्वत् तत्र पुनः आलोच्यमानः तत्र पुरतः भासमानः पदार्थः सहकारतरुः इति ज्ञायते इत्युक्तम्। अत्र तु प्रत्येकं हि व्यञ्जकत्वे सति उत्तरैः अस्फुटाभिव्यक्तिः,
पूर्वैश्च स्फुटाभिव्यक्ति स्यात् इति व्युत्क्रमेण उच्चारणं स्यात्। सर्वेपि समानाः किल। प्रथमतः औ इत्युक्तं, सामान्यतः अभिव्यक्तिर्जाता, पुनः ग इति उक्तम्, इतोपि सम्यक् अभिव्यक्तिर्जाता इत्यपि उच्यतां। तर्हि व्युत्क्रमेण उच्चारणं स्यात्। अतः अपेक्षितक्रमविशेष, अपेक्षितः यः क्रमविशेषः तादृशक्रमविशेष विशिष्ट अनेक विजातीय नाद समुच्चयाश्रयणात् मया यद्यद् उक्तमस्ति तत्सर्वं भवताम् अभिव्यञ्जनार्थम् उक्तमस्ति। मया अर्थप्रत्यायनार्थं यद् उक्तमस्ति तत्सर्वं भवतां मते अभिव्यञ्जनार्थम् अपेक्षितक्रमविशेष अनेक विजातीय नाद समुच्चय आश्रयणात् अवश्यं पूर्वनाद आहित संस्कार सहित अंतिम नादाभिव्यंग्य स्फोटः। एवं वक्तव्यं, पूर्वनादैः आहितः यः संस्कारः, तत्संस्कार विशिष्टः यः अंतिमनादः, सः नादः स्फोटम् अभिव्यनक्ति इति वक्तव्यं। तत्र तुल्या संस्कारकल्पना, तुल्या संस्कारकल्पना। यद्वा तवैव इयं संस्कारान्तरकल्पना मत्प्रक्षे तु स्मृतिहेतुभिरेव संस्कारैः सिद्ध्यति अर्थावगतिरिति न संस्कारान्तरं कल्पनीयम्। तव मते संस्कारान्तरकल्पना अतिरिक्ता, तव मते संस्कारान्तरकल्पना अतिरिक्ता, मत्पक्षे तु स्मृतिहेतुभिरेव संस्कारैः इति उच्यते। भवतां मते संस्कारान्तरकल्पना अतिरिक्ता, मत्पक्षे तु संस्कारान्तरं न कल्प्यते। स्मृतयः भवन्ति किल, तत्र अनुभवः भवति चेत् स्मृतिर्भवति। स्मृतिहेतुः संस्कारः एव अर्थावगतिहेतुः इति मया स्वीक्रियते। भवतां मते संस्कारशब्देन पृथक् कश्चन संस्कारः उच्यते। यः संस्कार नादैः अभिव्यक्तिः भवति, तत्र नादैः पूर्वनादैः आहितः कश्चन संस्कारः। अयं संस्कारः स्मृतिहेतु संस्कारः नास्ति, प्रसिद्धः संस्कारः नास्ति। प्रसिद्धः संस्कारस्तावत् अनुभवजन्या स्मृतिहेतुर्भावना इति उच्यते। तादृशसंस्कारः भवता नोच्यते, तादृशसंस्कारः भवता नोच्यते इति अतिरिक्तः कश्चन संस्कारः भवता कल्पनीयः। ननु ममापि त एव भविष्यन्ति। स्मृतिहेतवः ये संस्काराः ते एव संस्काराः ममापि मते भविष्यन्ति इति आरभते। श्वः पश्यामः वा?